ब्रह्मलोके च ये सर्पा शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पा वासुकी प्रमुखाश्रये नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना सन्तु मे सदा। रुद्रलोके च ये सर्पा तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना सन्तु मे सदा। गाण्डवस्य तथा दाहे स्वर्गास्ते अन्ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना सन्तु मे सदा। सर्पसत्ते च ये सर्पाः आस्तिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना भव सर्वदा। मलये चैव ये सर्पा कार्कोढप्रमुखाश्रये नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना सन्तु मे सदा। धर्मलोके च ये सर्पा वैधराणां समाश्रितः नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना सन्तु मे सदा। ये सर्पा पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना सन्तु मे सदा। ग्रामे वा यदि वा अरण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना सन्तु मे सदा। पृथिव्यां चैव ये सर्पा ये सर्पा विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना सन्तु मे सदा। रसाचले च ये सर्पा अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीधा प्रसन्ना सन्तु मे सदा।